ॐ इदं श्रेष्ठं ज्योतिषां ज्योतिरागाच्चित्रः प्रकेतो अजनिष्टविभ्वा यथा प्रसूता सपितुः सवायं एवारात्र्युषसे योनिमारैक ऋषद्वत्सा ऋषतीष्वेत्यागादारैगुकृष्णा सदनान्यस्याः समानबन्धो अमृते अनुचेद्यावावर्णं चरत आमिनाने समानो अध्वा स्वस्रोरनन्तस्तमन्यान्याचरतो देवशिष्टे न मेथे ते दतस्थतुः सुमेघेन कोशासा समनसा विरूपे भास्वती नेत्री सोनृता नाम चेति चित्रा विदुरो न आवह प्रार्प्या जगद्व्यो नो राजो अख्यदुषा अजे गर्भुवनानि विश्वा जिह्मष्ये चरितवे भगोन्या भोगय इष्टये राज उत्वम् दभ्रं पश्यद्भ्य उर्विजा विचक्ष उषा अजे गर्भुवनानि विश्वा क्षत्राय त्वं श्रवसे त्वं महीया इष्टये त्वमर्थमिव त्वमित्यै विसदृशा जीविताभिः प्रचक्ष उषा अजे गर्भुवनानि विश्वा एषा दिवो दुहिता प्रत्यदर्शिव्युच्छन्ति जुवतिः शुक्रवासाः विश्वस्येषा नापार्थिवस्य वस्व उषो अद्येह सुभगे व्युच्छा परायतीनामन्वेति पाथ आयतीनां प्रथमा शश्वतीनाम् व्युच्छन्ति जीवमुदीरयन्त्युषामृतं कञ्चन बोधयन्ति उषो यदग्निं समिधे चकर्थवियदाभश्चक्षसा सूर्यस्य यन्मानुषान्यक्ष्यमाणाम् अजेगस्तद्देवेषु चकृषे भद्रमप्नाः किजात्यायत्समजा भवातिजाभ्योषुर्याश्च नूनं व्युच्छान् अनुपूर्वाः कृपते वावशाना प्रदीध्यानाजोषमन्याभिरेति ईजुष्टे जे पूर्वतरमपश्यन् व्युच्छन्ति मुषसम्मर्त्यासः अस्माभिरो न प्रतिचक्ष्या भूतो तेजन्ति जे अपरीषु पश्यान् यावयद्वे एषार्तपारतेजास्वं नावरी सोनृता ईरजन्ति सुमङ्गलीर्बिभ्रति देववीति विहाद्योषश्रेष्ठतमाव्योच्छ शश्वत्पुरोषाव्यवासदेव्यथो अद्येदं व्यावो मघोनी अथो व्योच्छादुत्तरां अनुद्यो न जरामृता चरति स्वधाभिः व्या अञ्जभिर्दिव आतास्मद्यौदपकृष्णान्निर्णिजं देव्या वः प्रबोधयन्त्यरुणेभिरश्वैरोषायाति सुयुजारथेन आवहन्ति पोष्यावार्याणि चित्रं केतुं कृणुते चेकिताना
ईजुषीणामुपमा शश्वतीनां विभातीनां प्रथमोषाव्यश्वैत उदीर्ध्वं जीवो असर्न आगादपप्रागात्तम आज्योतिरेति आरैक्पन्थाञ्जातवे सूर्या जागन्वजत्र प्रतिरन्त आयुः स्योमनाभाच उदिजर्तिवह्निस्तवानो रेभ उषसो विभातीः अद्यातदुच्छगृणते मघोञ्जस्मे आजुर्निदिदेः प्रजावत् या गोमतीरुषसः सर्ववीराभ्युच्छन्ति दाशुषे मर्त्याय वाजोरिवसूनृतानामुदर्केता अश्वदा अश्नवत्सोमसुत्वा माता देवानामदितेरनीकं यज्ञस्य केतुर्बृहती विभाहि प्रशस्तिकृद्ब्रह्मणे नो व्यो उच्छानो जने जनय विश्ववारे यच्चित्रमप्न उषसो वहन्ति जानाय शशमानाय भद्रम् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः इमा रुद्राय तपसे एकपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृळानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छन्तयोश्च मनुराजे जे पिता तदश्यामतवरुद्रप्रणीदिशो अश्यामते सुमतिन्दे वजज्यया क्षयद्वीरस्य तव रुद्रमीढ्वः सुम्नाजन्निद्विषो अस्माकमाचरारिष्टवीराजुहवामते हविः त्वेषं वयं रुद्रं यज्ञसाधं पङ्कुं कविमवसे निह्वयामहे आरे अस्मद्दैव्यं हेळो अस्य तु सुमतिमिद्वयमस्यावृणीमहे दिवो वराहमरुशङ्कपर्दिनं त्वेषं रोपन्नमसा निह्वयामहे हस्ते बिभ्रद्भेषजावार्याणि शर्म वर्मच्छर्दिरस्मभ्यं सत इदं पित्रे मरुतामुच्यते वचस्वादोऽस्वादीयो रुद्राय वर्धनम् रास्वाचनो अमृतमर्तभोजनन्त्मने तोकाजतनजाय मृळा मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वदेः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिषः मानस्तोकेतनये मान आयौ मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तः सदमित्वा हवामहे उपते स्तोमान् पशुपा इवाकरं रास्वापितर्मरुतां सुम्नमस्मे भद्राहिते सुमतिरमृळयत्तमाथा भजमभ इत्ते वृणीमहे
आरेते एकोऽघ्नमुतपोरुषघ्नं क्षयद्वीरसुम्नभस्मेते अस्तु मृळा च नो अधि च ब्रूहि देवाधा च नः शर्म यच्छद्विबर्हाः अवोच मनमो अस्मा अभस्य वशृणोतु नो हवं रुद्रो मरुत्वान् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धः पृथिवी उत द्यौः चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुषश्च सूर्यो देवीमुषसं रोचमानां मर्यो न योषामभ्येति पश्चात् यत्र नरो देवयन्तो युगानि वितन्वते प्रतिभद्राय भद्रम् भद्रा अश्वा हरितः सूर्यस्य चित्रा एतक्वा अनुमाद्यासः नमस्यन्तो दिव पृष्ठमस्थः परिद्यावा पृथिवी यन्ति सद्यः तत्सूर्यस्य देवत्वं तन्महित्वम् अध्याकर्तोर्विततं सञ्जभार यदेदयुक्तहरितः सधस्थादाद्रात्रिवासस्तरुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरुपस्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ति अद्यादेवा उदिता सूर्यस्य निरंहसः विप्रता निरपद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः नासत्याभ्यां बर्हिर्भप्रवृञ्जे स्तोमां इयर्म्यभ्रिजे भवाताः या वर्भगाय विमदाय जायांसे नाजुवान्यो हतो रथेन वीळुपद्मभिराशु हेमभिर्वा देवानां वा ज्योतिभिः शासदाना तद्रासभो नासत्या सहस्रमाजायमस्य प्रधने जिगाय तुग्रोह भुज्यमश्विनोदमेघे रजिन्न कश्चिन्ममृवां अवाहाः तमोहधर्नौभिरात्मन्वतीभिरन्तरिक्षप्रद्भिरपोदकाभिः तिस्रः क्षपस्त्रिरः तिव्रजद्भिर्नासत्या भुज्यमोहथुः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरथैः शतपद्भिः षडश्वैः अनारम्भणे तदवीरजेथामनास्थाने अग्रभणे समुद्रे यदश्विना ऊहथुर्भुज्यमस्तं शतारित्रान्नावमादस्थिवांसम् यमश्विना ददथु श्वेतमश्वमघाश्वा यशश्वदित्स्वस्ति तद्वान्धात्रं महिकीर्तेऽन्यं भूत्पयित्वो भाजी सदमिद्धव्यो अर्यः युवन्नरास्तुवते पज्रिजाज कक्षीवते अरदतं पुरन्धिम्
कारोतराच्छफदश्वस्य वृष्णः शतं कुम्भां असिञ्चतं सुराजाः हिमेनाग्निं घ्रं समवारजेथां पितुमते मूर्जमस्मा अधत्तम् ऋबीसे अत्रिमश्विना वनीतमुन्निन्यथः सर्वगणं स्वस्ति परापतन्ना सत्यानुदेथामुच्छाबद्धं चक्रधुर्जिह्मवारम् क्षरन्नापो नपायनाजराजे सहस्राज तृष्यते गौतमस्य जुजुरुषो नासत्योतभौरिं प्रामुञ्चतं द्रापि विभज्यमानात् प्रातिरतं दहितस्याजुर्दस्रादित्पदिमकृणुतं कनीनाम् तद्वा अन्नराशंस्यं राध्यं चाभिष्टिमन्ना सत्यावरोधम् यद्विद्वांसा निधिमिवापगोह्लमुद्धर्शतादोपथुर्वन्दनाय तद्वा अन्नरासनजेतं स उग्रमाविष्कृणोमि तञ्जतुर्नभृष्टिम् दध्यं हयन्मध्वा अथर्वणो वामश्वस्य शीर्ष्णा प्रयदेमुवाच अजो हवीन्ना सत्याकरावां महेजामन् पुरुभुजा पुरन्धिः श्रुतं दच्छासुरिवभद्रिमत्या हिरण्यहस्तमश्विना वदत्तम् आस्नो वृकस्य वर्तिकामभीके जुवन्नराना सत्यामुक्तम् उतो कविं पुरभुजा जुवं हकृपमाणमकृणुतं विचक्षे चरित्रं हि वेरिवाच्छेदि पर्णमाजाखेलस्य परितज्ञायाम् सद्यो जङ्घामाजसीं विष्पलाजैधने हिते सर्तवे प्रत्यधत्तम् शतं मेषान् वृक्के चक्षदानमृज्राश्वन्तं वितान्धं चकार तस्मा अक्षीणा सत्या विचक्ष आधत्तं दस्राभिषजावनर्वन् आभां रथं दुहिता सूर्यस्य कार्ष्मे एवातिष्ठदर्वता जयन्ति विश्वे देवा अन्वमन्यन्त हृद्भ्यः समुश्रिजाना सत्या सचेथे यदया तन्दिवो दासाय भर्त्यर्भरद्वाजाश्विना हयन्ता रेवदुवाहस च नो रथो वां वृषभश्च शिंशुमारश्च युक्ता रजिं सक्षत्रं सपत्यमाजस्वीर्यन्ना सत्या वहन्ता आजह्नावीं समनसोपवाजैस्त्रिरह्नो भागं दधति मयातम् परिविष्टं जाहुषं विश्वतस्यं सुगेभिर्नक्तमोहथोरजोभिः बिभिन्दुना सत्या रथेन विपर्वतां अजरजो अजातम् एकस्यावस्तो रावतं रणाजवशमश्विना सनजे सहस्रा निरहतं दुच्छुना इन्द्रवन्दा पृथुश्रवसो वृषणावरातिः शरस्य चिदार्चत्कस्यावतादानी चादुच्चाचक्रथुः पातवेवाः शजवे चिन्ना सत्या शचेभिर्जसुरजे स्तर्यं विप्यथुर्गाम्
अवस्यते स्तुमते कृष्णिजाजरुजो यतेनासत्या शचीभिः पशुन्न नष्टमिव दर्शनाय विष्णाप्पं ददथुर्विश्वकाय दशरात्रिरशिवेनानपद्यो नवनद्धं श्नथितमप्स्वा अन्तः विप्रदं रेभमुदनिप्रवृक्तमुन्निन्यथुः सोममिव स्रुवेण प्रभां तं सांस्यश्विना ववोचमस्य पतिस्यां सुगवः सुवीराः उत पश्यन्नश्नुवन् दीर्घमायुरस्तमिवेज्जरिमाणं जगम्याम् मध्वः सोमस्याश्विना मदाय प्रत्नो होता विभासदेवाम् बर्हिष्मतिरातिर्विश्रिता गीर्षाजातं नासत्योपवाजैः यो वामश्विना मनसो जबीजान् रथस्वश्वो विष आजिगाधि येन गच्छतः सुकृतो दुरोडन्तेन नरावर्तिरस्मभ्यैयातम् ऋषिन्नरावंहसः पाञ्चजन्यमृपेसादत्रिं मुञ्चथो गणेन मिनन्तादस्यो रशिवस्य माया अनुपूर्वं वृषणा चोदयन्ता अश्वन्नगोह्लमश्विना दुरेभैरऋषिन्नरा वृषणा रेभमप्सो सन्तं वृणीथो विप्रुतं दंसोभिर्नवाञ्जोर्यं पूर्व्याकृतानि सुषुप्वां सन्ननिररतेरुपस्थे सूर्यन्नदस्रातमसि क्षियन्तम् शुभे रुक्मन्न दर्शतन्निखातमुदोपधुरश्विना वन्दनाय तद्वान्नराशंस्यं वज्रियेण कक्षेवताना सत्या परिज्मन् शफादश्वस्य वाजिनो जनाय शतं कुम्भां असिञ्चतं वधूनाम् युवन्नरास्तुभते कृष्णिजाय विष्णाप्पं ददथुर्विश्वकाय घोषायै चित्पिदृशदे दुरोणे पतिञ्जोर्यन्त्या अश्विना वदत्तम् युवं श्यावायरुषति मदत्तं महः षोडस्या अश्विना कण्वाय प्रवाच्यन्तद्वृषणा कृतं वायन्नार्षदाजश्रवो अध्यधत्तम् पुरोवर्पांस्यश्विना दधानानि पेदव ऊहथुराशुमश्वम् सहस्रसां वाजिनमप्रदेतमहिहनं श्रवस्या अन्तरुत्रम् एतानि वां श्रवस्या सुदानो ब्रह्माङ्घोषं सदनं रोदस्योः यद्वां वज्रासो अश्विना हवन्ते जातमिषा च विदुषे च वाजम् सोनोर्मानेनाश्विना गृणाना वाजं विप्राज पुरणारदन्ता अगस्त्ये ब्रह्मणा वावृधाना संविष्पलान्ना सत्यारिणीताम् कुहजान्ता सुष्टुतिं काव्यस्य दिवो न पाता वृषणाशयुत्रा हिरण्यस्येव कलशन्निखातमुदोपधुर्दशमे अश्विनाहन्न युवञ्च वानमश्विना जरन्तं पुनर्युवानं चक्रधुः शचीभिः युवोरथं दुहिता सूर्यस्य सहस्रजाना सत्या वृणीता
युवन्तुग्राजपूर्व्येभिरेवैः पुनर्मन्यावभवतं युवाना युवं भुज्यपर्णसो निःसमुद्राद्विभिरोहथुररुज्रेभिरश्वैः अजो हवेदश्विनाथौ ग्र्यो वां प्रोह्यः समुद्रमौ व्यथिर्जगन्वान् निष्टमो हथुः सुयुजारथे न मनो जवसा वृषणा स्वस्ति अजो हवेदश्विना वर्तिका वामास्नो यत्सेममुञ्चतं वृकस्य विजयुषा जयथुः सान्वद्रेर्जातं विश्वाचो अहतं विषेण शतं वेशान् वृक्ये मामहानन्दमः प्रणीतमशिवेन पित्रा आक्षे रुद्राश्वे अश्विनावधत्तं ज्योतिरन्धाय चक्रधुर्विचक्षे शुनबन्धाय भरमह्वयत्सा वृकेरश्विना वृषणा नरेति जारः कनेन इव चक्षदानरुद्राश्वः शतमेकं च मेषान् महीवा मोतिरश्विनामजो भोरुतस्रामन्धिष्ण्या संवृणीथः अथा युवामिदह्वजत्वरं धिरागच्छतं सीं वृषणावपोभिः अधेनुं दस्रास्तर्या अंविषक्तामपिन्वतं शजवे अश्विनागाम् युवं शचेभिर्विपदाय जाजान्यो हथः पुरमित्रस्य जोषाम् यवं वृकेणाश्विना वपन्तेशं दुहन्ता मनुषाय दस्रा अभिदस्यम्बकुरेणाधमन्तो रुज्योतिश्चक्रधुरार्याज आथर्वणाजाश्विना दधीचेष्व्यं शिरः प्रत्ययैरजतम् स वां मधुप्रवोचद्रता जन्त्वाष्ट्रय्यद्दस्रावपि कक्ष्यं वाम् सदा कवि सुमतिमा चके वां विश्वाधिजो अश्विना प्रावतं मे अस्मे रजिन्ना सत्या बृहन्तमपत्यसाचं श्रुत्यं रराथाम् हिरण्यहस्तमश्विना रराणा पुत्रन्नरावद्रिभत्या अदत्तम् त्रिधा हस्यावमश्विना विकस्तमुज्जीवस ऐरजतं सुदानु एतानि वामश्विना वीर्याणि प्रपूर्व्याण्यायवो वोचन् ब्रह्म कृण्वन्तो वृषणाजुबभ्यां सुवीरासो विदथमावदेमा अवां रथो अश्विना श्येन पत्वा सुमृळीकस्ववायात्वर्वाङ् यो मर्त्यस्य मनसो जवीजान्त्रिबन्धुरो वृषणा वातरंहाः त्रिबन्धुरेण त्रिव्रता रथेन त्रिचक्रेण सुव्रता जातमर्वाग पिन्वतङ्गाजिन्वतमर्वतो नो वर्धयतमश्विना वीरमस्मे प्रवद्यामना सुव्रता रथेन दस्रा विभं शृणुतं श्लोकमद्रेः किमङ्गवां प्रत्यवर्तिङ्गमिष्ठाहुर्विप्रासो अश्विना पुराजाः आवांश्येनासो अश्विना वहन्तु रथे युक्ता स आशवः पतङ्गाः
ये अप्तुरो दिव्यासो न गृध्रा अभिप्रजो नासत्यावहन्ति आभाम्रथैयुपतिस्तिष्ठदत्र जुष्ट्वेन रादुहिता सूर्यस्य परिभामश्वावपुषः पतङ्गावजो वहन्वरुषा अभीके उद्वन्दनमैरतं दंसनाभिरुद्रे बन्धस्रावृषणाशचीभिः निष्टौग्र्यम्बारजथः समुद्रात् पुनश्च वानं चक्रथुर्युवानम् युवमत्र जेवनीताय तप्तमोर्जमो मानमश्विनावधत्तम् युवं कण्वाजापिरिप्ताय चक्षुः प्रत्यधत्तं सुष्ठुतिञ्जजुषाणा युवन्धेनं शजवेनाधितायापिन्वतमश्विना पूर्व्याय अमुञ्चतं वर्तिकामं हसोनिः प्रतिजङ्घां विष्पलाया अधत्तम् युवं श्वेतं वेदभ इन्द्रज्योतमहिहनमश्विना दत्तमश्वम् जोहोत्रमर्यो अभिभूतिभुग्रं सहस्रसां वृषणं वीड्वङ्गम् तावान्नरास्ववसे सुजाता हवामहे अश्विना नाधमानाः आन उपवसुमता रथेन गिरो जुषाणा सुपिता जजातम् आश्येनस्य जवसा नूतनेनास्मे जातन्ना सत्या सजोषाः हवेहि वामश्विना रातहौ यशश्वत्तमाया उषसोऽव्युष्टौ आवाम्रथं परमायं मनोजुवं धीराश्वै यज्ञियं जीवसे हुवे सहस्रकेतुं वनिनं शतद्वसुं सृष्टिपानं परिबोधामभिप्रजाः ऊर्ध्वाधीतिः प्रत्यस्य प्रजा मन्यधा जिषस्मन्समयन्त आदिशाः स्वदामि घर्मं प्रतिजं ज्योतज आवामूर्जाने रथमश्विनारुहत संयन्वितः पस्प्रधानासो अग्मतशुभे मखा अमिता जाजभोरणे युवोरः प्रवणे चेकिते रथो यदश्विना वहतः सूरिमावरम् युवं भुजम्भुरमाणं विभिर्गतं स्वयुक्तिभिर्निवहन्ता पितृभ्यः यासिष्ठं भर्तरवृषणा विजेन्या अन्दिवो दासाजमहि चेति भामवाः युवोरश्विना वपुषे जुवाजुजं रथं वाणीजे मधुरस्य शर्ध्यम् आवाम्बति त्वं सख्याय जग्मुषी जोषा वृणीतजेन्या युवाम्बती युवं रेभं परिशोतेरुरुष्यथो हिमेन घर्मं परितप्तमत्रजे युवं शजोरभसं पिप्यथुर्गविप्रदीर्घेण वन्दनस्तार्यायुषा युवं वन्दनन्निररतञ्जरण्यजा रथन्नदस्राकरणासमिन्वतः क्षेत्रादाविप्रं जनथो विपन्यजा प्रभामत्र विधते दंसनाभुवत् अगच्छतं कृपमाणं परावति पितुः स्वस्य त्यजसा निबाधितम्
स्वर्वतीरित ऊतीर्युवारः चित्रा अभीके अभवन्नभिष्टयः उतस्याभां मधुमन्मक्षिकारपन्मदे सोमस्योषिजो हुवन्यते युवन्दधे च मन अविवासथोऽथा शिरः प्रतिभामश्व्यं वदत युवं पेदवे पुरुवारमश्विना स्पृधां श्वेतं तरुतारं दुवस्यथः शर्यैरभिद्यं वृतनासु दुष्टरं चरकृत्यमिन्द्रमिव चर्षणीसहम् काराधध्योऽत्राश्विनाभाङ्को भाञ्जोष उभयोः कथा विधात्यप्रचेताः विद्वांसा विद्युरः पृच्छेद विद्वानित्था परो अचेताः नो चिन्नमर्ते अक्रौ ता विद्वांसा हवामहे भान्तानो विद्वांसा मन्ववोचेतमद्या प्रार्चद्दयमानो युवाकुः विपृच्छामि पाक्या आनदेवान् वषट्कृतस्याद्भुतस्य दस्रा पातञ्च सह्यसो जुवञ्चरभ्यसो नः प्रजाघोषे भृगपाठेन शोभे जजा वाचा यजति वज्रिजो वा प्रैषयोर्न विद्वान् श्रुतङ्गा यत्रन्तकपानस्याहं चिद्धिरिरेभाश्विनावाम् आक्षेषु भस्पतिदन्न युवं ह्यास्तं महोरं युवं भाजन्निरततं सतम् तानो वसोऽसु गोपास्यादं पातन्नो वृकादघायोः मा कस्मै धातमभ्यमित्रिणे नो मा कुत्रा नो गृहेभ्यो धेनवो गुः स्तनाभुजो अशिश्वीः दुहेजन्मित्रधितये जुवाकुराजे च नो मिमेतं वाजवत्यै ईशे च नो मिमेतं धेनुमत्यै अश्विनो रसनं रथमनश्वं वाजिनीवतोः तेनाहं भूरिचाकना अजं समहमातनो ह्याते जनां अनो सोमपेयं सुखो रथाः अधस्वप्नस्य निर्भिदे भुञ्जतश्च रेपताः उभातावस्रिनश्यतः कदित्थानृङ् पात्रं देवयतां श्रवद्गिरो अङ्गिरसां तुरण्यन् प्रजदानड्विष आहर्म्यस्योरुक्रं सते अध्वरे जजत्रः स्तम्भेद्धत्यां सधरुणं वृषाय द्रुभुर्वाजा जद्रविणन्नरोगोः अनुस्वजां महिषश्चक्षतौरां मे नामश्वस्य परिमातरङ्गोः नक्षद्धवमरुणेः पूर्व्यं राट्तुरो विषामङ्गिरसामनुद्योन तक्षद्वज्रन्नियुतं तस्तम्भद्यां चतुष्पदे नर्या जद्विपादे अस्य मदे स्वर्यन्दारताजापि व्रतमुत्सृजानामनेकम् यद्ध प्रसर्गे त्रिककुं निवर्तद पद्रुहो मानुषस्य दुरोवः
तुभ्यं पयोजत्पितरा वनीतां राधः सुरेतस्तुरणे भुरण्यो शुचिजत्ते रेक्ष्ण आजजन्त सपर्दुघाजाः पज उस्रिजाजाः अध प्रजग्ने तरणिर्मम त्वप्ररोच्यस्या उषसो न सूराः इन्दुर्येभिराष्टस्वेदु हव्यैः स्रुवेण सिञ्चञ्जरणाभिधाम स्विद्ध्मा यद्वनधितिरपस्यात् शूरो अध्वरे परिरोधनागोः यद्ध प्रभासि कृत्व्याम् अनुद्यो ननर्विषे पश्विषे तु राजा अष्टामहो दिव आदो हरि इहद्यं नासाहमभियो धान उत्सम् हरिञ्यत्ते बन्दिनं दुक्षन् वृधे गौरभसमद्रिभिर्वाताप्यम् त्वमाजसं प्रतिवर्तजो गोर्दिवो अश्मानमुपनीतमृग्वा कुत्साजयत्र पुरोहोतभन्वञ्छुष्णवनन्तैः परिजासि बधैः पुराजत्सो रस्तमसो अपि ते स्तमद्रिवः फलिगं हेतिमस्य शुष्णस्य चित्परिहितं यदोजो दिवस्परिसुग्रथितं तदादाः अनुत्वा महीपाजसि अचक्रेद्याभाक्षामामदतामिन्द्रकर्मन् त्वं रत्रमाशयानं शिरासु महो वज्रेण शिश्वपो वराहुम् त्वमिन्द्रनरिजोजां अभो नृन्तिष्ठावादस्य सुयुजो महिष्ठान् यन्ते काव्य उशना मन्दिनन्दाद्व्रत्रहणं पार्यं ददक्ष वज्रम् त्वं सूरो हरितो रामजो नृन्भरच्चक्रमेतशोदायमिन्द्र पुरास्य पारन्नवतिन्नाव्या नामपि कर्तमवर्तयो यज्योन् त्वन्नो अस्या इन्द्रदुर्हणायाः पाहि वज्रिवो दुरितादभीके प्रणो वाजान् रथ्यो अश्वबुद्ध्या निषेजं धिश्रवसे सोनृतायै मासाते अस्मत्सुमतिरविदसद्वाजप्रमहः समिषो वरन्त आनो भजमघवन् गोश्वर्यो मंहिष्ठास्ते सधमादस्याम इति प्रथमाष्टके अष्टमोऽध्यायः।